अथ श्री महागणेश पंचरत्न स्तोत्रम् श्री गणेशाय नमः। मुदाकरात् मोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासि लोकरंजकं अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशु नाशकं नमामितं विनायकं नतेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारि निर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशंकरं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारि पूर्वनन्दनं सुरारि गर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहम् प्रजल्भति प्रभातके हृदि स्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रता समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीमच्छङ्करभगवत्पादाचार्यकृतं श्रीमहागणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्। श्रीसङ्कष्टनाशनगणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीसङ्कष्टनाशनगणेशस्तोत्रं सम्पूर्णम्।
ಅಥ ಶ್ರೀ ಗಣೇಶಾಷ್ಟೋತ್ತರಶತನಾಮಾವಲಿ. ಧ್ಯಾನಂ ಗಜವದನಮಚಿಂತ್ಯಂ ತೀಕ್ಷ್ಣದಂಷ್ಟ್ರಂ ತ್ರಿನೇತ್ರಂ ಬೃಹದುದರಮಶೇಷಂ ಭೂತಿರೂಪಂ ಪುರಾಣಂ ಅಮರವರಸುಪೂಜ್ಯಂ ರಕ್ತವರ್ಣಂ ತ್ರಿನೇತ್ರಂ ಪಶುಪತಿಸುತಮೀಶಂ ವಿಘ್ನರಾಜಂ ನಮಾಮಿ. ಓಂ ಅಕಲ್ಮಷಾಯ ನಮಃ. ಓಂ ಅಗ್ನಿಗರ್ಭಕ್ಷಿದೇ ನಮಃ. ಓಂ ಅಗ್ರಣ್ಯೇ ನಮಃ. ಓಂ ಅಜಾಯ ನಮಃ. ಓಂ ಅದ್ಭುತಮೂರ್ತಿಮತೇ ನಮಃ. ಓಂ ಅಧ್ಯಕ್ಷಾಯ ನಮಃ. ಓಂ ಅನೇಕಾಚಿತಾಯ ನಮಃ. ಓಂ ಅವ್ಯಕ್ತಮೂರ್ತಯೇ ನಮಃ. ಓಂ ಅವ್ಯಯಾಯ ನಮಃ. ಓಂ ಆಶ್ರಿತಾಯ ನಮಃ. ಓಂ ಇಂದ್ರಶ್ರೀಪ್ರದಾಯ ನಮಃ. ಓಂ ಇಕ್ಷುಚಾಪಧೃತೇ ನಮಃ. ಓಂ ಉತ್ಪಲಕರಾಯ ನಮಃ. ಓಂ ಏಕದಂತಾಯ ನಮಃ. ಓಂ ಕಲಿಕಲ್ಮಷನಾಶನಾಯ ನಮಃ. ಓಂ ಕಾಂತಾಯ ನಮಃ. ಓಂ ಕಾಮಿನೇ ನಮಃ. ಓಂ ಕಾಲಾಯ ನಮಃ. ಓಂ ಕುಲಾದ್ರಿಭೇತ್ರೇ ನಮಃ. ಓಂ ಕೃತಿನೇ ನಮಃ. ಓಂ ಕೈವಲ್ಯಸುಖದಾಯ ನಮಃ. ಓಂ ಗಜಾನನಾಯ ನಮಃ. ಓಂ ಗಣೇಶ್ವರಾಯ ನಮಃ. ಓಂ ಗತಿನೇ ನಮಃ. ಓಂ ಗುಣಾತೀತಾಯ ನಮಃ. ಓಂ ಗೌರೀಪುತ್ರಾಯ ನಮಃ. ಓಂ ಗ್ರಹಪತಯೇ ನಮಃ. ಓಂ ಚಕ್ರಿಣೇ ನಮಃ. ಓಂ ಚಂಡಾಯ ನಮಃ. ಓಂ ಚತುರಾಯ ನಮಃ. ಓಂ ಚತುರ್ಬಾಹವೇ ನಮಃ. ಓಂ ಚತುರ್ಮೂರ್ತಿನೇ ನಮಃ. ಓಂ ಚಂದ್ರಚೂಡಾಮಣಯೇ ನಮಃ. ಓಂ ಜಟಿಲಾಯ ನಮಃ. ಓಂ ತುಷ್ಟಾಯ ನಮಃ. ಓಂ ದಯಾಯುತಾಯ ನಮಃ. ಓಂ ದಕ್ಷಾಯ ನಮಃ. ಓಂ ದಾಂತಾಯ ನಮಃ. ಓಂ ದೂರ್ವಾಬಿಲ್ವಪ್ರಿಯಾಯ ನಮಃ. ಓಂ ದೇವಾಯ ನಮಃ. ಓಂ ದ್ವಿಜಪ್ರಿಯಾಯ ನಮಃ. ಓಂ ದ್ವೈಮಾತ್ರೇ ನಮಃ. ಓಂ ಧೀರಾಯ ನಮಃ. ಓಂ ನಾಗರಾಜಯಜ್ಞೋಪವೀತಿನೇ ನಮಃ. ಓಂ ನಿರಂಜನಾಯ ನಮಃ. ಓಂ ಪರಸ್ಮೈ ನಮಃ. ಓಂ ಪಾಪಹಾರಿಣೇ ನಮಃ. ಓಂ ಪಾಶಾಂಕುಶಧರಾಯ ನಮಃ. ಓಂ ಭೂತಾಯ ನಮಃ. ಓಂ ಪ್ರಮತ್ತಾದೈತ್ಯಭಯದಾಯ ನಮಃ. ಓಂ ಪ್ರಸನ್ನಾತ್ಮನೇ ನಮಃ. ಓಂ ಬೀಜಾಪೂರಫಲಾಸಕ್ತಾಯ ನಮಃ. ಓಂ ಬುದ್ಧಿಪ್ರಿಯಾಯ ನಮಃ. ಓಂ ಬ್ರಹ್ಮಚಾರಿಣೇ ನಮಃ. ಓಂ ಬ್ರಹ್ಮದ್ವೇಷವಿವರ್ಜಿತಾಯ ನಮಃ. ಓಂ ಬ್ರಹ್ಮವಿದುತ್ತಮಾಯ ನಮಃ. ಓಂ ಭಕ್ತವಾಂಛಿತದಾಯಕಾಯ ನಮಃ.
ॐ भक्तविघ्नविनाशनाय नमः ॐ भक्तिप्रियाय नमः ॐ मायिने नमः ॐ मुनिस्तुत्याय नमः ॐ मूषकवाहनाय नमः ॐ रमार्चिताय नमः ॐ लम्बोदराय नमः ॐ वरदाय नमः ॐ वागीशाय नमः ॐ वाणीप्रदाय नमः ॐ विघ्नराजाय नमः ॐ विधये नमः ॐ विनायकाय नमः ॐ विबुधेश्वराय नमः ॐ वीतभयाय नमः ॐ शक्तिसंयुताय नमः ॐ शान्ताय नमः ॐ शाश्वताय नमः ॐ शिवाय नमः ॐ शुद्धाय नमः ॐ शूर्पकर्णाय नमः ॐ शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसाय नमः ॐ श्रीकण्ठाय नमः ॐ श्रीकराय नमः ॐ श्रीदाय नमः ॐ श्रीपतये नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ समाहिताय नमः ॐ शर्वतनयाय नमः ॐ शार्वरीप्रियाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ सर्वात्मकाय नमः ॐ सामघोषप्रियाय नमः ॐ सिद्धार्चितपदाम्बुजाय नमः ॐ सिद्धिदायकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ सौम्याय नमः ॐ स्कन्दाग्रजाय नमः ॐ स्तुतिहर्षिताय नमः ॐ स्थूलकण्ठाय नमः ॐ स्थूलतुण्डाय नमः ॐ स्वयं कर्त्रे नमः ॐ स्वयं सिद्धाय नमः ॐ स्वलावण्यसुतासारजितमन्मथविग्रहाय नमः ॐ हरये नमः ॐ हृष्टाय नमः ॐ ज्ञानिने नमः ॐ गणपतये नमः इति श्रीगणेश अष्टोत्तरशतनामावली सम्पूर्णा। हरिः ॐ अथ श्रीमहागणपतिसहस्रनामस्तोत्रम्। अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणकऋषिः महागणपतिर्देवता नानाविधानिच्छन्दांसि भूमितिबीजम्
तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम् मम श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् बीजापूरगदेक्षुकार्मुकरुजाचक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाणरत्नकलशश्रोत्यत्कराम्भोरुहः ध्येयो वल्लभया सपत्नकरया श्लिष्टोज्ज्वलद्भूषया विश्वोत्पत्तिविपत्तिसंस्थितिकरो विघ्नेश इष्टार्थदः ॐ श्रीगणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्बटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मविप्रियः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरतः खण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेवस्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्रजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुस्तेजाः शिवः शोकहारी गौरीसुखावहः उमाङ्गमलजो गौरीतेजो भूस्वधुनीभवः यज्ञकायो महानादो गिरिवर्ष्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुश्रुतिः ब्रह्माण्डकुम्भचिद्व्योमभालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमिषोऽर्कसोमदृक्
गिरीन्द्रैकरतो धर्माधर्मोष्ठः सामब्रह्मितः ग्रहर्षदशनो वाणी जिह्वो वासवनासिकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकः तारकानखः व्योमनाभिः श्रीहृदयो मेरुपृष्टोर्णवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरूर्दस्रजानुकः पातालजङ्घो मुनिपात् कालाङ्गुष्टस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियक्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यपो मन्ता गणपो विष्टपीबली यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवतीशिरो रत्नम् सत्यानित्यावतंसितः सविघ्ननाशी पीठः सर्वशक्त्युम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णिकः पीनजङ्घः श्लिष्टजानुः स्थूलो रुःपोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गतः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः रक्तेक्षणो रक्तकरो रक्ततालवोष्ठपल्लवः श्वेतश्वेताम्बरधरः श्वेतमालाविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरः शार्ङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गतः इक्षुचापथरशूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशालिपञ्जीरभृत्सदन्तभृत् कल्पवल्लीधरो विश्वाभयदेककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्थाम्रफलश्चूतकलिकाभृत्कुठारवान्
पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुंदरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मा महेश्वरः महीवराह वामांगो रतिकंदर्प पश्चिमः आमोद मोद जननः संप्रमोद प्रमोदनः संवर्धित महावृद्धि रुद्धि सिद्धि प्रवर्धनः दन्तसौ मुख्य सुमुखः कांतिकंदलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतवै मुख्य दुर्मुखः विघ्नसंपल्लवः पद्मः सर्वोन्नतमतद्रवः विघ्नकुण्डिम्रचरणो द्राविणी शक्तिसत्कृतः तीव्राप्रसन्ननयनो ज्वालिनीपालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तभद्रश्रीरधिष्ठितवसुन्धरः वसुधारामदोन्नादो महाशङ्खनिधिप्रियः नमद्वसुमती माली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादि सर्वाशा वारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जया परिकरो विजया विजयावहः अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी पालनः कामकामिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जो कुम्भीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिहतिर्च्युतोऽमृतमक्षरः अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयोमलः अमेयसिद्धिरद्वैतमघोरोऽग्निसमाननः अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जितः आकुकेतन आशापूरक आखुमहारथः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इध्मप्रिय इडाभाग इडावानिन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानप्रिय ईतिः ईशणात्रयकल्पान्त ईहामात्रविवर्जितः
उपेन्द्र उडुभुन्मौलिरुडुनाथकर प्रियः उन्नतानन उत्तुंग उदारस्त्रिदशाग्रणीः ऊर्जस्वानूष्मलमद ऊहापोह दुरासदः रुक्यजुस्सामनयन वृद्धि सिद्धि समर्पकः ऋजुचित्तैक सुलभो ऋणत्रय विमोचनः लुप्त विघ्न स्वभक्तानां मुक्त शक्तिः सुरद्विषाम् लुप्त श्रीर्विमुखार्चानां लूता विस्फोटनाशनः एकारपीठ मध्यस्थ एकपादकृतासनः एजिताखिल दैत्यश्रीरेधिताखिल संश्रयः ऐश्वर्यनिधिरैश्वर्यमेहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावत समाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौर्धत्य दैत्य औन्नत्य निःसमः अङ्कुशसुरनागानामङ्कुशाकारसंस्थितः अह समस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दीकलभाननः कर्मसाक्षी कर्मकर्ता कर्माकर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गः खान्तान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचारतो गुह्यो गुह्यागमनिरूपितः गुह्याशयो गुणाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः ङकारवाच्यो ङाकारो ङकाराकारशुण्डभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिश्चर्वणलालसः छन्दश्छन्दोद्भवश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो चाप्यो जिह्वासिंहासनप्रभुः स्रवद्गण्डोल्लसद्धानछङ्कारारिभ्रमाकुलः टङ्कारस्फारसम्रावष्टङ्कारमणिनूपुरः थद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डोटाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौङ्को ढुण्ढिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदविनिरूपितः ताराकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानं तमोदया दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः दंष्ट्रालग्नद्वीपघटो देवार्धनृगजाकृतिः धनं धनपतेर्बन्धुर्धनदोधरणीधरः ध्यानैकप्रकटोऽध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदम् परात्परः पशुपतिः पशुपाशविमोचनः
పూర్ణానందః పరానందః పురాణపురుషోత్తమః పద్మప్రసన్నవదనః ప్రణతాజ్ఞాననాశనః ప్రమాణప్రత్యయాతీతః ప్రమాణార్థనివారణః ఫణిహస్తః ఫణిపతిః హూత్కారః ఫణితప్రియః బాణార్చితంఘ్రియుగలో బాలకేలికుతూహలీ బ్రహ్మ బ్రహ్మార్చితపదో బ్రహ్మచారీ బృహస్పతిః బృహత్తమో బ్రహ్మపరో బ్రహ్మణ్యో బ్రహ్మవిప్రియః బృహన్నాదాగ్ర్యచీత్కారో బ్రహ్మాండావలిమేఖలః భ్రూక్షేపదత్తలక్ష్మీకో భర్గో భద్రో భయాపహః భగవాన్ భక్తిసులభో భూతిదో భూతిభూషణః భవ్యో భూతాలయో భోగదాతా భూమధ్యగోచరః మంత్రో మంత్రపతిర్మంత్రీ మతమత్తో మనోమయః మేఖలాహీశ్వరో మందగతిర్మందనిభేక్షణః మహాబలో మహావీర్యో మహాప్రాణో మహామనాః యజ్ఞో యజ్ఞపతిర్యజ్ఞగోప్తా యజ్ఞఫలప్రదః యశస్కరో యోగయోగ్యో యాజ్ఞికో యాజకప్రియః రసో రసప్రియో రస్యో రంజకో రావణార్చితః రాజ్యరక్షాకరో రత్నగర్భో రాజ్యసుఖప్రదః లక్ష్యో లక్ష్యపతిర్లక్ష్యో లయస్థో లడ్డుకప్రియః లాసప్రియో లాస్యకరో లాభకృల్లోకవిశ్రుతః వరేణ్యో వన్హి వదనో వంద్యో వేదాంతగోచరః వికర్తా విశ్వతశ్చక్షుర్విధాతా విశ్వతో ముఖః వామదేవో విశ్వనేతా వజ్రనివారణః వివస్వద్బంధనో విశ్వాధారో విశ్వేశ్వరో విభుః శబ్దబ్రహ్మశమప్రాప్యః శంభుశక్తిగణేశ్వరః శాస్తాశిఖాగ్రనిలయః శరణ్యః శంబరేశ్వరః షడ్ఋతుకుసుమస్రగ్నీ షడాధారః షడక్షరః సంసారవైద్యః సర్వజ్ఞః సర్వభేషజభేషజం సృష్టిస్థితిలయక్రీడః సురకుంజరభేదకః సింధూరితమహాకుంభః సదసద్భక్తిదాయకః సాక్షీ సముద్రమథనః స్వయం వేద్యస్వదక్షిణః స్వతంత్రసత్యసంకల్పః సామగానరతః సుఖీ హంసో హస్తిపిశాచీషో హవనం హవ్యకవ్యభుక్ హవ్యం హుతప్రియో హృష్టో ఉల్లేఖామంత్రమధ్యగః క్షేత్రాధిపక్షమాభర్తా క్షమాక్షమపరాయణః క్షిప్రక్షేమకరక్షేమానందాక్షోణీసురద్రుమః ధర్మప్రదోర్ధదః కామదాతా సౌభాగ్యవర్ధనః విద్యాప్రదో విభవతో భుక్తిముక్తిఫలప్రదః అభిరూప్యకరో వీరశ్రీప్రదో విజయప్రదః సర్వవశ్యకరో గర్భదోషః పుత్రపౌత్రదః మేధాదః కీర్తితః శోకహారీ దౌర్భాగ్యనాశనః ప్రతివాదిముఖస్తంభో రుష్టచిత్తప్రసాదనః పరాభిచారశమనో దుఃఖః బంధమోక్షదః లవస్త్రటిః కళాకాష్ఠా నిమేషస్తత్పరక్షణః ఘటీముహూర్తః ప్రహరో దివానక్తమహర్నిశం పక్షో మాసర్వయనాప్తయుగం కల్పో మహాలయః రాశిస్తారాతిథిర్యోగో వారః కర్ణమంశకం లగ్నం హోరాకాలచక్రం మేరుః సప్తర్షయో ధ్రువః రాహుర్మందః కవిర్జీవో బుధో భౌమః శశీరవిః కాలః సృష్టిః స్థితిర్విశ్వం స్థావరం జంగమం జగత్ భూరాపోగ్నిర్మరుద్వ్యోమాహంకృతిః ప్రకృతిః పుమాన్ బ్రహ్మా విష్ణుశివో రుద్ర ఈశ శక్తిః సదాశివః
त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितशैला भूतं भव्यं भवोद्भवः सांख्यं पातञ्जलं योगं पुराणानि श्रुतिः स्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं मानुषं पाञ्चरात्रकम् शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः सुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट् द्वौषट् क्वषट् नमः ज्ञानं विज्ञानमानन्दो बोधः संवित् समो समः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एको नेकस्वरूपधृक् विरूपो द्विभुजो द्व्यक्षो द्विरतो द्विपरक्षकः त्वयि मातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिः त्रिशक्तीशः त्रिलोचनः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्विभयभञ्जनः षट्तर्कदूरश्चट्कर्मा षड्गुणश्चड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः सप्तच्छन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृत् अष्टपत्राम्बुजासनः अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसंसेव्यो अष्टवसुवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविः प्रियः अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः
दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशमहारुद्रैः सुतश्चैकादशाक्षरः द्वादशद्विदशाष्टादि दोर्दण्डास्त्रिनिकेतनः त्रयोदशाभिधा भिन्नो विश्वे देवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशाद्यविद्याढ्यचतुर्दश जगत्पतिः साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः तिथिपञ्चदशाकारस्तिथ्या पञ्चदशार्चितः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्त दश सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादशपुराणकृत् अष्टादशैषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशनिपुण्यष्टिसमष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिरष्टादशविचादिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा चतुर्विंशाख्यपूरुषः सप्तविंशतितारेषः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवादीशश्चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः नमदेकोनपञ्चाशद्नरुद्वर्गलनिर्गलः चतुष्षष्ठ्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दश्शतधृतिः शतपत्रायते क्षणः शतानीकः शतमखः शताधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनामसंस्तुत्यः सहस्राक्षवलापः दशसाहस्रफणिभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रपाठितः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तानामनन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः इति वै नायकं नाम्नां सहस्रमिदमीलितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलं ऐहिकामुष्पिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिः दाक्षिण्यं धर्मशीलता जगत्संवननं विश्वसंवादो वेदपाटवम् सौभाग्यपाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता
ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपात् भवेत् वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थे सदा स्वस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षो ग्रहभयापहम् साम्राज्यसुखदं सर्व सम्पत्नमदमर्दनम् समस्तकलहध्वंसी दग्धबीजप्ररोहणम् दुःस्वप्नप्रशमनम् क्रुद्धस्वामिचित्तप्रसादनम् षड्वर्गाष्टमहासिद्धि त्रिकालज्ञानकारणम् परकृत्यप्रशमनम् परचक्रप्रमर्दनम् सङ्ग्राममार्गे सर्वेषाम् इदमेकम् जयावहम् सर्ववन्ध्यत्वदोषघ्नम् गर्भरक्षैककारणम् पठ्यते प्रत्यहम् यत्र स्तोत्रम् गणपतेरिदम् देशे तत्र दुर्भिक्षमीतयो दुरितानि च न तद्येहम् जहातिष्वीः यत्रायम् जप्यते स्तवः क्षयकुष्ठप्रमेहार्षभगन्धरविशूचिकाः गुल्मम् प्लीहानमश्मानमतिहारम् महोदरम् कासम् श्वासमुदावर्तम् शूलम् शोभामयोदरम् शिरोरोगम् वमिम् हिक्काम् गण्डमालामरोचकम् वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम् आगन्तु विषमम् शीतम् उष्णम् चैकाहिकादिकम् इत्याद्युक्तमनुक्तम् वा रोगादोषादिसम्भवम् सर्वम् प्रशमयत्याशु स्तोत्रस्यास्य सकृज्जपः प्राप्यतेऽस्य जपात्सिद्धिः स्त्रीशूद्रैः पतितैरपि सहस्रनाममन्त्रोऽयम् जपितव्यः शुभार्तये महागणपते स्तोत्रम् सकामः प्रजपन्निदम् इच्छया सकलान् भोगान् उपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्रब्रह्मशर्वादिवसत्मसु कामरूपः कामगतिः कामतः कामदेश्वरः भुक्त्वा यथेप्सितान् भोगान् अभीष्टैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवाभ्याम् कृपया पुत्रनिर्विशेषम् च लालितः शिवभक्तः पूर्णकामो गणेश्वरवराद्मुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन् नित्यम् भक्त्या विघ्नेशतत्परः योगसिद्धिम् पराम् प्राप्य ज्ञानवैराग्यसंयुतः निरन्तरे निराबाधे परमानन्दसंज्ञिते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृते यो नामाभिहुतैर्दत्तैः पूजयेदर्चयीन्नरः राजानो वश्यताम् यान्ति रिपवो यान्ति दासताम् तस्य सिद्ध्यन्ति मन्त्राणाम् दुर्लभाश्चेष्टसिद्धयः मूलमन्त्रादपि स्तोत्रम् इदम् प्रियतमम् मम नभस्ये मासि शुक्लायाम् चतुर्थ्याम् मम जन्मनि दुर्वाभिर्नामभिः पूजाम् तर्पणम् विधिवच्चरेत् अष्टद्रव्यैः विशेषेण कुर्याद्भक्तिसुसंयुतः तस्येप्सितम् धनम् धान्यम् ऐश्वर्यम् विजयो यशः भविष्यति न सन्देहः पुत्रपौत्रादिकम् सुखम् इदम् प्रजपितम् स्तोत्रम् पठितम् श्रावितम् श्रुतम् व्याकृतम् चर्चितम् ध्यातम्
विमृष्टमभिवन्दितम् इहामुत्र च विश्वेषाम् विश्वैश्वर्यप्रदायकम् स्वच्छन्दचारिणाप्येष येन सन्धार्यते स्तवः सरक्षते शिवोद्भूतैः गणैरत्यष्टकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम् दानैरशेषैरखिलैर्व्रतैश्च तीर्थैरशेषैरखिलैर्मखैश्च न तत्फलं विन्दति यद्गणेश सहस्रनामस्मरणेन सद्यः एतन्नाम्नां सहस्रं पठति दिनमणो प्रत्यहं प्रोज्जिहानि सायं मध्यं दिने वा ऋषवणमथवा सन्ततं वाचनो यः सस्यादैश्वर्यधुर्यः प्रभवति वचसां कीर्तिमुच्चैस्तनोति दारिद्र्यं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः अकिञ्चनोऽप्येकचित्तो नियतो नियतासनः प्रजपंश्चतुरो मासान् गणेशार्चनतत्परः दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञा परमेश्वरी आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चार्तिनाशः कीर्तिर्नित्यावदाता भवति खलु न वा कान्तिरव्याज भव्या पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यदन्यच्च तत्तत् नित्यं यस्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम् गणञ्जयो गणपतिः हेरम्भो धरणीधरः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः अमोघसिद्धिरमृतमन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशापूरगोवरदः कलः काश्यपो नन्दनो वाचा सिद्धो ठुन्धिर्विनायकः मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान् उपायनं ददेद्भक्त्या मत्प्रसादं चिकीर्षति वत्सरं विघ्नराजोऽस्य तथ्यमिष्टार्थसिद्धये यस्तौति मद्गतमना समाराधनतत्परः स्तुतो नाम्ना सहस्रेण तेनाहं नात्र संशयः नमो नमः सुरवरपूरिताङ्घ्रये नमो नमः निरुपममङ्गलात्मने नमो नमः विपुलदयैकसिद्धये नमो नमः करिकलभाननायते किङ्किणीगणरचितचरणः प्रकटितगुरुमितचारुकर्णः मदचललहरी कलितकपोलः शमयतु दुरितं गणपतिनाम्ना इति श्रीगणेशपुराणे उपासनाखण्डे ईश्वरगणेशसंवादे गणेशसहस्रनामस्तोत्रम् समाप्तम् तत्सत् श्रीमहागणपतिचरणारविन्दार्पणमस्तु ॐ शान्ति शान्ति शान्तिः हरिः ॐ